प्रियदर्शकाः अभिनन्दनम्। वार्तावल्याः नवेस्मिन् अष्टानवतितमे अङ्के नमनपूर्वकं स्वागतं भवतां भवतीनां च। अत्रहं रेखा। अयमहं नारायणदत्तः। आपूर्वतः सुदूरपश्चिमम् आलोकं लोकान्तरं च विलसेत् अपूर्वमिदं संस्कृतवाग्वैभवम्। अहो, मर्यादाविविधिरूपं प्रकथनमेतत्। परं मर्यादितं विधानं ज्ञात्वा मर्यादामानस्तु सदा परिपालनीयः। अस्तु, परं स च अनुकरणीयः मर्यादापूर्णो विधिः केन शिक्षणीयः? एतदर्थं सुभाषितम् अतिरिच्य कः खलु सुलभः शिक्षकः? प्रलये भिन्न मर्यादाः भवन्ति किल सागराः, सागराः भेदमिच्छन्ति प्रलये पिन साधवः। जिस सागर को हम इतना गंभीर समझते हैं, प्रलय आने पर वह भी अपनी मर्यादा भूल जाता है और किनारों को तोड़कर जल थल एक कर देता है। पर श्रेष्ठ व्यक्ति तो संकटों का पहाड़ टूटने पर भी मर्यादाओं का उल्लंघन नहीं करता। Even apparently calm-looking ocean breaks its barriers during times of cyclone and submerges the land. But great ones never break the barrier of calmness, even when faced with mountain-like troubles. Satyameva, maryada vamanana vihatavya, maryada manascha vidhatavya sada, iti srishta purushacharanam pramanam. Aam, param sansare tu etad vaiparityam eva drishtipatham ayati. Syannama etat, satyapi evam sansarana shile sansare susthite dusthite erva, अति प्रवाहेपि काल मर्यादा नोल्लंघनीया। साप्ताहिक प्रकृति परासु प्रवाही वार्तासु संततम् अस्याः एव काल मर्यादायाः अनुपालनाय यत्यते अस्माभिः। भारतीय अंतरिक्ष अनुसंधान संघटनेन श्रीहरिकोटातः जीसैट 9 इत्याख्यः 30+2000 किलोग्राम मितभारयुतः दक्षिण एशियोपग्रह साफल्येन प्रक्षेपितः। सार्क देशानां कृते उपहारस्वरूपेण प्रक्षेपितेन अमुना उपग्रहेण आपदाकाले संचार संपर्क संस्थापने साहाय्यं भविष्यति। सममेव सार्क देशानां मध्ये पारस्परिक संबंधाः दृढी भविष्यन्ति। अधिनियंत्रण रेखं पाकिस्तान पक्षतः पुनरेकवारं बर्बरतया अमानवीय कृत्यम अकारी। जम्मू कश्मीरस्य पुंछ क्षेत्रे अधिनियंत्रण रेखं पाकिस्तानीय गोलिका प्रहारे वीरभट्टद्वयं हुतिं प्राप्तम्। पाकिस्तानीय सैनिकैः शवयोः विरूपणं कृतम्। भारत शासनेन पाकिस्तानस्य क्रूर कार्याचरणमिदं भर्त्सितम्। भारतीय सेनया न्यगादि पाकिस्तानाय यथासमयं यथोचितम् उत्तरं प्रदास्यते। केदारनाथ मन्दिरस्य कपाटोद्घाटनेन समं यात्रा समारब्धा। सर्वादौ प्रधानमंत्री नरेंद्र मोदी केदारनाथ मंदिरे विशेष पूजा अर्चना अकरोत्। तदनु प्रधानमंत्री हरिद्वारे पतंजलि शोध संस्थानस्य उद्घाटनं व्यदधात्। प्रायेण 200 कोटि रूप्यकमित व्ययेन निर्मिते केन्द्रे अत्याधुनिक यंत्राणि प्रयुज्य आयुर्वेदिक औषधानि उत्पाद्यन्ते। राष्ट्रपतिना प्रणव मुखर्जिना 64वां राष्ट्रीय चलचित्र पुरस्काराः विधीयिनाः। अक्षय कुमारः सर्वश्रेष्ठाभिनेतृत्वेन, के विश्वनाथश्च दादासाहेब फाल्के बहुमानेन उपायनीकृतौ। भारत तुर्की राष्ट्राभ्याम आतंकवादिभ्यः शरणं साहाय्यं च सुलभायित्रीन् विरुध्य कार्याचरणस्य आवश्यकता दृढतया प्रतिपादिता। प्रधानमन्त्रिणं नरेन्द्र मोदिनम् अथ च तुर्क्याः राष्ट्रपतिमन्तरा प्रतिनिधिमण्डलस्तरे सम्भाषणं सञ्जातम्। पुनश्च उभयोः देशयोः मध्ये सन्धित्रयं हस्ताक्षरैः प्रमाणीकृतम्। केन्द्र शासनेन ऐषमः बैंक नियमन संशोधनाध्यादेशः अधिसूचितः। वित्तमंत्री अरुण जेटली प्रावोचत् यत् अध्यादेशेन बैंकानां वर्धमानायाः अनर्जक परिसंपत्तेः निवर्धने साहाय्यं भविष्यति। मध्यकालिक प्राचीनकालिक भारतीय कला प्रदर्शनस्य महत्व विषये अवधानपूर्वकं दिल्लीस्थे भारतीय विद्याभवने द्विदिवसीया संगोष्ठी एका आयोजिता। तत्र हि हिन्दुस्तानीय कर्णाटकीय संगीतम् अधिकृत्य विद्वज्जनैः परिचर्चितम्। प्रभावपूर्णे परिस्थिति विशेषे हि संसारे प्रवाहैक्यं कस्मै न रोचेत? परं साम्प्रतिके संसारे तु ऐक्यं नहि, अपि तु नैक्यमेव अधिकं दरीदृश्यते। यतः ऐक्यं विभज्य द्वित्वं अनेकत्वं प्रति वा आसाद्यते। दर्शनाभिमुखो भूत्वा अपि दर्शनतत्वं मीमांसते। उचितम् उत्प्रेक्षितम्। शांकरम् अद्वैतं रामानुजीयं च विशिष्टाद्वैतं मतं बहुधा चर्च्यते अर्चयते चापि। अस्तु,
मतद्वयस्य सांक्षिप्तिकी चर्चा आवश्यकी, यतः अचिरमेव आचार्यद्वयस्य जन्मोत्सवोऽपि श्रद्धया अनुपालितः। सामाजिकविषमताः विरुध्य सङ्घर्षाय कृतप्रयत्नस्य महात्मनः रामानुजाचार्यस्य साहस्रीं जयन्तीमुपलक्ष्य अस्य महात्मनः पुण्यस्मृतौ प्रधानमन्त्रिणा नरेन्द्रमोदिना प्रेषमुद्राङ्क एकः प्रकाशितः। प्रसङ्गेऽस्मिन् तेन प्रतिपादितं यन्महात्मना रामानुजाचार्येण सामाजिकैकात्मतायै महान् सङ्घर्षो विहितः। निर्धन दलित पश्चवर्तिनां वर्ग्याणां कल्याणाय च आजीवनं प्रयतितम्। महात्मना रामानुजाचार्येण न केवलं लोकाः बोधवचनैः प्रबोधिताः, अपि तु इमे बोधाः स्वीयव्यवहारेष्वपि आत्मसात् कृताः। प्रधानमन्त्री प्रत्यपादयत् यद् रामानुजाचार्येण समाजविभेदिन्यः निःशेषाः अपि परम्पराः प्रबलतया विरोधिताः। हजार साल पहले सारी परंपराओं के खिलाफ कितना बड़ा जबरदस्त कन्विक्शन होगा, भीतर कैसी अंतर चेतना होगी जो उन्हें ये करने के लिए सामर्थ्य देती थी। इतः पूर्वं लब्ध प्रतिष्ठा वैष्णव महात्मा चिन्नाजी आर स्वामी सूचना प्रसारण मंत्रिणं वेंकैया नायडू महाभागं अमिलत् आशीर्वचोभिश्च अनुगृहीतवान्। अवसरेऽस्मिन् चिन्नाजी आर स्वामी प्रत्यबोधयत् यद् रामानुजाचार्येण स्वीयं विशिष्टाद्वैत सिद्धान्तम् अवलम्ब्य वैष्णव मतस्य प्रचार प्रसारेण सहैव पश्चवर्ति वर्ग्याः अपि शक्तिमत्वाय प्रचोदिताः। It was that Ramanujacharya who gave mantra even to the downtrodden people and said we are all equal before God. पुण्यात्मा रामानुजाचार्यः पेरम्बुदूर नगरे अन्यतम ब्राह्मणकुले लब्धजन्म आसीत्। रामानुजाचार्येण प्रायः नवसंख्याकाः ग्रन्थाः विरचिताः। पावनी इयं भारतभूमिः नाना पुण्यात्मनाम् अवतारस्थली निगद्यते। रामानुजाचार्योऽपि एषु अन्यतमो विशेषः। अस्य च बोधवचांसि अद्यतनेऽपि काले प्रासङ्गिकताम् आवहन्ति। एकात्मतायाम् अस्ति शक्तिः सन्निहिता, इयं च शक्तिः समर्थ भारत विषयिणीं मनोधारणां भूरिशो द्रढयति। एनामेव परम्परां प्राबल्येन प्रतिष्ठापयितुं जम्मू कश्मीरे श्रीनगरे शङ्कराचार्य जयन्ती प्रसङ्गे विशिष्टमेकम् आयोजनं सम्पन्नम्। आयोजनेऽस्मिन् नानास्थलेभ्यः समागताः धर्म मार्तण्डाः समवेताः। सब इस सनातन धर्म से थोड़ा थोड़ा लेते हैं, कोई हवन को लेता है, कोई सिमरन को लेता है, कोई ध्यान को लेता है, ये सब चीज़ इसी में से है। इस अभियान का मकसद है तो सारे देशवासियों को एक रहने के लिए, एक जुड़कर एक रहने के लिए हम ये स्लोगन देते हैं। केरल राज्ये ये कालडी ग्रामे अष्टम शताब्दी ये अष्टाशीति तमे वर्षे वैशाख मासे शुक्लपक्षे पंचम्यां तिथौ आदि शंकराचार्यः आविरभवत्। सनातन धर्म संस्थापनार्थाय तेन राष्ट्रे धाम चतुष्टयं प्रतिष्ठापितं, नाना देवस्थलानि च पुनरुज्जीवितानि। वार्तावली वृत्तं डीडी न्यूज। उत्तिष्ठत जाग्रता प्राप्य वरान् निबोधत, ईदृशं हि मन्त्ररूपं कथनं समेषामपि आचार्याणाम् उत्थानं जागरणं गमनं ज्ञानं वा आचिन्वन्ति आचार्याः। अपि ज्ञायते यद् अत्र प्राप्य शब्दार्थस्तु ज्ञानात्मकः गत्यात्मको वा, यतो विना सद्गतिं सद्ज्ञानं कुतः। सुदृढमेतत्। समुत्कृष्टं ज्ञानं तु न केवलं शास्त्रपठनमात्रम् अपेक्षते, अपि तु समग्रं लौकिकाचरणमपि गाहते। एतत् वैशिष्ट्यवशादेव सम्प्रति स्मराम्यहं गुरुरवीन्द्रनाथ ठाकुरम्। कश्चन कविः, कथाकारः, गीतकारः, सङ्गीतकारः, नाट्यकारः, निबन्धकारः, सममेव च चित्रकारोऽपि। एषः किल गुरुदेवो रवीन्द्रनाथ ठाकुरः।
नूनम् अमुनैव भारतीय संस्कृतेः उदात्तम् उत्तमरूपं पाश्चात्यदेशेभ्यः प्रख्यापितं, पाश्चात्यसंस्कृतेश्च परिचयः भारतीयेभ्यः उपपादितः। गुरुदेवो रवीन्द्रनाथः जगति अनन्यः कविः, यस्य गीतिद्वयं भारते बांग्लादेशे च उभयत्रापि राष्ट्रगानगौरवमावहति। जनगणमन इति भारतीयराष्ट्रगीतस्य, अमार शोनार बांग्ला चेति बांग्लादेशीय राष्ट्रगीतस्य च रचयिता रवीन्द्रनाथः एकषष्ट्युत्तराष्टादशशततमे वर्षे मे मासीये सप्तमेहने कोलकातायां जन्म अलभत। ब्रह्मसमाजनेतुः देवेन्द्रनाथ ठाकुरस्य असावासीत् कनिष्ठः पुत्रः। बाल्यादेव रवीन्द्रनाथः कथा कविता लेखनं प्रति रुचिमान् आसीत्। संगीत समाराधनप्रियेण रवीन्द्रनाथेन संगीतकलायाः अमूर्ता काचित् शैली विकसिता, इयं चैव परवर्तिकाले रवीन्द्रसङ्गीतरूपेण लोकप्रियतां गता। गीतांजलिः इत्याख्या तदीया काव्यकृतिः विंशशताब्दीये त्रयोदशे वर्षे नोबेल् बहुमानेन सभाजिता। जगति दुरापन्नः जलियांवाला बागस्थलीयः नृंशशतमो नरसंहारः रवीन्द्रनाथ ठाकुरेण नितरां निर्भत्सितः। अस्मै हत्याकाण्डाय च विरोधरूपेण तेन आङ्ग्लशासनेन उपाहृतः नाइटहुड इति बहुमानः प्रत्यावर्तितः। गतशताब्दीये एकचत्वारिंशे वर्षे ऑगस्ट मासीये सप्तमे दिने प्रतिभामण्डितः एषः साहित्यकारः कोलकातानगरे स्वीयजन्मस्थल्यामेव स्वीयाम् इहलीलां समाप्य परलोकम् उपगतवान्। वार्तावलीवृत्तं डीडी न्यूज। शिक्षकः उपाध्यायः आचार्यः गुरुः सन्ति नैके शब्दाः तादृशाय पुरुषाय, यो हि कमपि शिक्षयति ग्राहयति वा नूतनं किमपि। मन्ये वार्तावली अपि विना शिक्षकं शिक्षणं वा अपूर्णा इव। नमस्कारः। भवतां भवतीनां च अद्य पुनः संस्कृतशिक्षणक्रमे हार्दं स्वागतम्। पूर्वतनकक्षायां वयं सन्धिं पठितवन्तः। अद्य वयं वर्णानाम् उच्चारणविषये पठिष्यामः। संस्कृते जानन्ति भवन्तः वर्णाः भवन्ति। तत्र एकः श्लोकः वर्तते, नृत्तावसाने नटराजराजः ननाद ढक्कां एषः डमरु, एषः ढक्का अपि कथ्यते, ढक्का अपि कथ्यते। तत्र सूत्राणि सन्ति माहेश्वरसूत्राणि। कानि सूत्राणि? माहेश्वरसूत्राणि। भवन्तः जानन्ति? जानन्ति, अहं वदामि, भवन्तः अपि वदन्तु। ऐ उण् रि ऋक् ए औं ए औच् हय व रट् लण् यं गण् नं झभय घड् दस् जब् गड् दस् खप् चटत् चट् तव कपय षष् षर् हल्। सम्यक्। एतेषु सूत्रेषु संस्कृतस्य वर्णमाला विद्यते। स्वराः सन्ति, व्यञ्जनानि सन्ति। एवं प्रकारेण स्वराः ते भवन्ति ये स्वयमेव उच्चार्यन्ते, कस्यापि साहाय्यं नहि वाञ्छन्ति, ते स्वयमेव उच्चार्यन्ते स्वरा। तु स्वरेषु अस्ति, स्वरेषु अ इति ह्रस्वः, अ आ इति दीर्घः, यथा अ अज तत्र ह्रस्वः, आम्रः अत्र दीर्घः, इ इति ह्रस्वः, इ इति दीर्घः, इ इक्षु, इक्षु भवति न वा, ईश्वरः भवति, उ इति ह्रस्वः, उ इति दीर्घः, उष्ट्रः, ऊर्णः, तत्र ऊर्णवस्त्रं भवति। एवमेव रि, ऋषि, रि दीर्घः अपि भवति। रि, रि स्वरः वर्तते, किन्तु अस्य प्रयोगः अस्मिन् काले नैव भवति, वैदिके संस्कृते भवति। ए ऐ ओ औ एते सदैव दीर्घः भवन्ति। तत्र एकः अन्यः स्वरस्य अन्यः प्रकारः वर्तते, प्लुतः। किमस्ति? आह इति प्लुतः, इ इति ह्रस्वः, इ इति दीर्घः,
इति प्लुतः उ इति ह्रस्वः उ इति दीर्घः उ इति प्लुतः ए ऐ ओ औ एतेषां ह्रस्वः न भवति एतेषां दीर्घः भवन्ति एते प्लुता च भवन्ति ओम् ओम् ए अत्र आगच्छतु है न एतानि व्यञ्जनानि एतानि व्यञ्जनेषु अत्र एतानि व्यञ्जनानि वर्गीयानि व्यञ्जनानि क वर्ग च वर्ग ट वर्ग त वर्ग स्पर्शापि कथ्यन्ते स्पर्शापि एते अन्तस्थाः एते ऊष्माणाः अनुस्वारः विसर्गः अनुस्वारः जानन्ति य र ल व इति अन्तस्थः श ष स ह इति ऊष्माणाः व्यञ्जनानि स्वरस्य सहयोगेन उच्चार्यन्ते व्यञ्जनानि स्वरस्य सहयोगेन उच्चार्यन्ते यथा क क इत्यस्मिन् अ वर्तते क इत्यस्मिन् अन्यथा हलन्तं व्यञ्जनं भवति यदा आ मात्रा भवति तदा का किन्तु यदा प्लुता भवति तदा किं भविष्यति का यथा कोकिलः करोति किं करोति कू कू अत्र प्लुता वर्तते अत्र किमस्ति प्लुता वर्तते सम्प्रति एकं गीतम् उपवनम् आवश्यकं प्रदूषणं मास्तु भोजनम् आवश्यकं दुर्भिक्ष मास्तु पठनम् आवश्यकम् आलस्यं मास्तु संस्कृतम् आवश्यकं विकृतं तु मास्तु साधु सम्पन्ना इयं कक्षा आगामिसप्ताहे पुनः मेलिष्यामः नमस्कारः यथा हि व्यञ्जनवर्णः न कदाचित् विस्मरेद् नाम वरस्वभावम् उच्चारणसहायकं च कमपि स्वरवर्णम् उचितं भणितम् अनया एव दिशा चलचित्रदर्शकाः अपि कथं विस्मर्तुं शक्नुयुः अभिनयपटुं वराननम् अचिरमेव दिवङ्गतं विनोदखन्ना वर्यम् चलचित्रजगति कदाचित् काले तु प्रतिनायकस्य पर्यायभूतः प्रख्यायते स्म क्रूरकर्मा कश्चित् जनः तमो वृत्तिको वा पुरुषः एषा धारणा प्रतिपतां नीता व्यूढोरस्केण मनोमोहकेन अभिनेत्रा विनोदखन्ना इत्यनेन अभिनयजगति च कालान्तरेण असौ नायकरूपेणापि चलचित्रेषु प्रतिष्ठाङ्गतः अगर हमारे साहब को कुछ हो गया तो मैं तुम लोगों को जिंदा नहीं छोड़ूंगा बताओ कि हमारे साहब को गोली किसने मारी खलकर्मा खलनायकः यो हि आत्यंतिक द्वेषभाजनी भूतः नितराम आनंदकः नायकश्च यो हि वैपुल्येन लोकस्नेहभाजनीभूतः असावासीत् अनुपमो अभिनेता विनोदः खन्ना हम तुम्हें चाहते हैं हम तुम्हें चाहते बाल्यादेव चलचित्रविषये आकृष्टचेताः विनोदः पैतृकव्यापारकर्म विहाय
चलचित्रोद्योगं स्वीय कर्मक्षेत्रत्वेन चितवान्। गतशताब्दीये अष्टषष्टितमे वर्षे मन्कामीत इति चलचित्रे प्रतिनायकस्य भूमिकायाम् अभिनीय तेन स्वीयं कार्यजीवनम् आरब्धम्। कोई होता जिसको अपना हम अपना कह लेते यारो, पास नहीं तो दूर ही होता, लेकिन कोई मेरा अपना। खल नायकतः नायक रूपेण पदार्पण कारिणाम् आद्य प्रवर्तको निगद्यते विनोदः खन्ना। स्वीय समकालीन समर्थाभिनेत्रिषु अन्यतमो विनोदः महानायकाय अमिताभ बच्चनाय प्रतिद्वंद्वी रूपः परिज्ञायते स्म। ओ तो अपने मोहल्ले वालों के सामने रोब जमा रहे तू, हां यहां का दादा है तू, हां और इस वर्दी की वजह से चुप बैठा है, हां चल देखता हूँ तेरे में कितना दम है। अभिनय जीवने प्रकृष्ट पदारूढस्य अस्य अभिनेतुः ओशो संगः ततश्च पुनरपि चलचित्र जगति प्रभावी पुनरागमनम् केवलं विनोद खन्ना कृते एव शक्यमुदीर्यते स्म। जब कोई बात बिगड़ जाए, जब कोई मुश्किल पड़ जाए, तुम देना साथ मेरा। राजनीति क्षेत्रे भी विनोदः खन्ना सुतराम सफलः सिद्धः। कालेस्मिन्नसौ चलचित्रेषु चरित्रभूमिकास्वपि यदा कदा आविरभवत्। निश्चल व्यक्तित्वरूपः प्रभावपूर्णाभिनयपटुश्चैषः लोकविनोदको विनोदः चलचित्रोपासकानां स्मृतिकुञ्जेषु चिरतरुणकुसुमम् इव चिराय विराजिष्यते। खल नायक भूमिकायां भवतु नायक भूमिकायां वा सर्वास्वेव भूमिकासु कुशलाभिनयं प्रस्तुय विनोदखन्ना स्वनाम स्वर्णाक्षरैः लोकहृत्सु आंकयत्। ननु अमर अकबर एंथनी चलचित्रस्य अन्यतम पात्रम् अमरमिव विनोदस्तु अभिनयकला जगति अमर पदवीमासन्नोऽस्ति। सम्प्रति विनोद खन्ना वर्य सम्पृक्तस्यैव अस्मदीय स्पर्धागीतस्य स्मारणम् अपेक्षितं स्यात्। दर्शकाः मन्ये भवन्तोऽपि समुचिताय पूर्णानुवादाय त्वरया च प्रेषणाय तत् प्रणबद्धाः स्युः साम्प्रतम्। तर्हि कथं विलम्बायते? अस्य मासस्य अष्टमदिनाङ्को हि वर्तते, एतदर्थम् अन्तिमावधेः। अधुना हि क्रमः समागतः दर्शकैः सम्प्रेषित सन्देशोल्लेखस्य। बेङ्गलूरुतः प्रेषितोऽस्ति अरविन्दकामतवर्येण। असौ वार्तावल्याः प्रत्यङ्कं स्वीयच्छात्रान् दर्शयित्वा व्यावहारिकं संस्कृतं च प्रयोक्तुं तान् स्तान् सततं प्रेरयति। अनया एव दिशा भवदीय सन्देशैः सह सङ्गच्छेत संस्कृतमयो ह्ययं वार्तावली कार्यक्रमः। अवश्यं सङ्गच्छध्वं संवदध्वम् इत्यादि वचनं तु सर्वैः सदानुपालनीयं सहैव। कदाचित् सहभावं विहाय एकाकिगमनमपि जीवनं विशेषयति इति नैव मन्मतम्, अपि तु जीवनदर्शनमर्मज्ञानामेव। आम्, जीवनदर्शनपारङ्गतस्य गुरोः रवीन्द्रनाथ ठाकुरस्य एकला चोलोरे इत्यस्य बांग्लामूलस्य गीतस्य संस्कृतसंस्करणद्वारापि एतदेव तथ्यं विव्रियते। तर्हि आस्वादयन्तु भवन्तः अनूदितं गीतमिदम्। अस्माञ्च अनुज्ञापयन्तु पुनर्मेलनाय। नमो नमः। यदि त्वत्मनि पीनायाति कोऽपि एकच्छलैः, यदि त्वत्मनि पीनायाति कोऽपि एकच्छलैः,
यदि निरवा सर्वे अरे अरे भाग्यहीन निरवा सर्वे यदि निस्पृह सर्वे जना सर्वे भीता यदि परम मुख सर्व जना सर्वे चकिता ततो मुक्त प्राणय रहो स्ववां मुख मन कथा स्वयं भणहि यदि त्वत् आत्मनि पीनायाति कोऽपि एक चलहि यदि त्वत् आह्वनि पीनायाति कोऽपि एक चलहि